हरिः ओम्। संस्कृतानुरागिणः सहृदयाः भारतीयवैदिकपरम्परायाः संरक्षणार्थं संवर्धनार्थं अनुवर्तनार्थं च अत्र मया कश्चन चिक्रोडप्रयासः क्रियमाणः वर्तते। जनेषु विद्यमानस्य विज्ञानस्य अर्थात् विशिष्टज्ञानस्य प्रकाशनार्थं प्रदीपनार्थं वा प्रश्नाः सन्ति। अत्र एतस्य विप्रप्रश्नाः इति संक्षिप्तनाम दत्तं मया। अत्र 20 प्रश्नाः सन्ति। प्रत्येकं प्रश्नस्य उत्तरं चिन्तयितुं 20 क्षणात्मकः 20 सेकेण्ड्स् कालः वर्तते। साहाय्यार्थं अ इ उ ऋ इति 4 विकल्पाः अपि भवन्ति। यदा प्रश्नाः आगच्छन्ति तदा विकल्पाः अपि आगच्छन्ति। भवन्तः समीचीनं विकल्पं चित्वा एकस्मिन् पत्रे पुस्तके वा लिखन्तु। अनन्तरम् उत्तरमपि परिशीलयन्तु। अन्ते युष्माभिः कति साधूत्तराणि दत्तानि इति प्रतिस्पन्दमञ्जूषायाम् अवश्यं लिखन्तु। कुतो विलम्बः? शुभमस्तु। विप्रप्रश्नाः अर्थात् विज्ञानप्रदीपकप्रश्नाः तृतीयः भागः। शुभमस्तु। प्रथमः प्रश्नः। पार्वत्याः मातुः नाम किम्? समयः आरब्धः अस्ति। 4 विकल्पाः आगताः। अ मेना, इ मेनका, उ हिमानी, ऋ दाक्षायणी। पार्वत्याः मातुः नाम किम्? शीघ्रम् उत्तरं लिखित्वा सिद्धाः भवन्तु। 20 क्षणात्मकः कालः समाप्तः अस्ति। पश्यामः साधु उत्तरं किमस्ति इति। अ मेना इति साधु उत्तरम्। द्वितीयं प्रश्नं पठामः। द्वितीयः प्रश्नः। चतुर्मुखस्य ब्रह्मणः वासस्थानं किम्? अत्र समयः आरब्धः अस्ति। 4 विकल्पाः आगताः। अ इ उ ऋ। अ पातालः, इ कैलासलोकः, उ सत्यलोकः, ऋ वैकुण्ठलोकः। चतुर्मुखस्य ब्रह्मणः वासस्थानस्य नाम किम्? चिन्तयन्तु उत्तरम्। सिद्धाः भवन्तु। समयः अतीतः इति ध्वनिः आगतः अस्ति। साधु उत्तरं पश्यामः। उ सत्यलोकः इति साधु उत्तरं। चतुर्मुख ब्रह्मणः वासस्थानस्य नाम अस्ति सत्यलोकः। अस्तु, तृतीयः प्रश्नः आगच्छति। सिद्धाः भवन्तु। अत्र अस्ति तृतीयः प्रश्नः। इन्द्रः केन वेषेण कर्णस्य समीपम् आगच्छत्? युद्धरङ्गे। समयः आरब्धः अस्ति। 4 विकल्पाः सन्ति अत्र। साधु उत्तरं चिन्वन्तु। अ व्याधस्य, इ तापसस्य, उ सन्यासिनः, ऋ ब्राह्मणस्य। इन्द्रः केन वेषेण कर्णस्य समीपम् आगच्छति? युद्धसमये। समयः अतीतः अस्ति। पश्यामः एतेषु 4 विकल्पेषु साधु उत्तरं किं भवति इति पश्यामः। ऋ ब्राह्मणस्य वेषं धृत्वा कर्णस्य समीपं गतः आसीत् इन्द्रः। अस्तु, इदानीम् अग्रिमः प्रश्नः आगच्छति। सिद्धाः भवन्तु। 4थः प्रश्नः। कालटी इति क्षेत्रे कः सन्यासी जन्म प्राप्तवान्? प्रसिद्धः सन्यासी कालटी इति क्षेत्रे जन्म प्राप्तवान् अस्ति। सः कः? समयः अतीतः अस्ति। समयः आरब्धः अस्ति। अ मध्वाचार्यः, इ रामानुजाचार्यः, उ शङ्कराचार्यः, ऋ माधवाचार्यः।
कालटिक्षेत्रे एषः सन्यासी जन्म प्राप्तवान् अस्ति, सः कः? उत्तरं लिखित्वा सिद्धाः भवन्तु। ओ, समयः अतीतः इति ध्वनिः श्रूयते। अस्तु, पश्यामः अत्र साधु उत्तरं किमस्ति इति। उ शङ्कराचार्यः इति साधु उत्तरं कालटिक्षेत्रे तस्य जन्म अभवत्। अस्तु, पञ्चमं प्रश्नं पश्याम। शुक्राचार्यस्य पुत्री का? शुक्राचार्यस्य पुत्री। समयः आरब्धः अस्ति, चत्वारः विकल्पाः आगताः। अ शान्तला, इ शकुन्तला, उ देववाणी, ऋ देवयानी। शुक्राचार्यस्य पुत्री का? पुत्र्याः नाम किम्? उत्तरं शीघ्रं लिखन्तु, सिद्धाः भवन्तु। समयः अतीतः अस्ति, पश्यामः। ऋ देवयानी इति शुक्राचार्यस्य पुत्र्याः नाम आसीत्। अभिनन्दनानि ये साधूत्तरम् अलिखन्। षष्ठः प्रश्नः अत्र अस्ति। श्रीरामस्य पितामहः कः? समयः आरब्धः अस्ति। अत्र चत्वारः विकल्पाः अपि आगताः। अ रघुः, इ अजः, उ दिलीपः, ऋ दशरथः। श्रीरामस्य पितामहः कः? पितामहस्य नाम किम्? शीघ्रं चिन्तनं कुर्वन्तु, साधूत्तरं चिन्वन्तु। समयः अतीतः, पश्यामः उत्तरम्। इ अजः इति साधु उत्तरमस्ति। श्रीरामस्य पितामहस्य नाम अजः। अस्तु, इदानीम् अग्रिमं प्रश्नं गच्छामः। सप्तमः प्रश्नः भवति अत्र। अभिषेकप्रियः देवः कः? 20 क्षणात्मकः कालः आरब्धः। चत्वारः विकल्पाः अत्र सन्ति। अ हरिः, इ हरः, उ शक्रः, ऋ गणेशः। साधूत्तरं किमस्ति अत्र? अभिषेकप्रियः देवः कः? शीघ्रं सिद्धाः भवन्तु, उत्तरं लिखित्वा। अस्तु, पश्यामः साधु उत्तरमत्र। इ हरः। हरः नाम शिवः अभिषेकप्रियः अस्ति। साधु उत्तरं लिखितवद्भ्यः अभिनन्दनानि। अष्टमः प्रश्नः। सिद्धाः भवन्तु, चिन्तनार्थं प्रश्नः आगतः अस्ति। शकुन्तलायाः माता का? समयः आरब्धः। उत्तरं चिन्वन्तु अत्र। अ रम्भा, इ उर्वशी, उ मेनका, ऋ मैना। शकुन्तलायाः मातुः नाम किम्? माता का? चिन्तनम् आरब्धं, सम्यक् लिखन्तु। ओ, समयः अतीतः इति घण्टानादः आगतः अस्ति। पश्यामः अत्र साधु उत्तरम्। उ मेनका शकुन्तलायाः माता आसीत्। अस्तु, अग्रिमं प्रश्नं पश्यामः अत्र इदानीं। प्रश्नः आगतः अस्ति। अग्निदेवस्य पत्नी का? नवमः प्रश्नः। समयः आरब्धः। चत्वारः विकल्पाः आगताः। अ छाया, इ स्वाहा, उ माया, ऋ कुशालः। अग्निदेवस्य पत्न्याः नाम किम्? अस्तु, समयः अतीतः। पश्यामः किं भवति साधूत्तरमत्र। अग्निदेवस्य पत्न्याः नाम अस्ति इ स्वाहा इति समीचीनम् उत्तरम्। अस्तु, पश्यामः दशमं प्रश्नम्। अत्र आगतः अस्ति प्रश्नः। हितोपदेशः इति कथाग्रन्थस्य रचयिता कः? समयः आरब्धः चिन्तनार्थम्। अत्र विकल्पाः सन्ति। अ विष्णुशर्मा, इ गुणाढ्यः, उ नारायणपण्डितः, ऋ कालिदासः। साधूत्तरं चिन्वन्तु।
कृतोपदेशः इति कथाग्रन्थस्य रचयिता। उत्तरं चिन्तितम् इति भावये। पश्यामः किमस्ति साधु उत्तरमिति। नारायणपण्डितः साधु उत्तरमस्ति। अभिनन्दनानि ये उत्तरं लिखितवन्तः। 11 प्रश्नः अत्र अस्ति। हिन्दूकालमानपद्धत्या गणेशचतुर्थी कस्मिन् मासे भवति? हिन्दूकालमानपद्धत्या गणेशचतुर्थी कस्मिन् मासे भवति? समयः आरब्धः। चिन्तनार्थम् अत्र 4 विकल्पाः सन्ति। अ भाद्रपद, इ श्रावण, उ चैत्र, ऋ कार्तिक। हिन्दूकालमानपद्धत्या गणेशचतुर्थी कस्मिन् मासे भवति? कदा आचरणं भवति? भाद्रपदमासे, श्रावणमासे, चैत्रमासे, कार्तिकमासे इति। उत्तरं प्राप्तम् इति भावयामि। पश्यामः किमस्ति साधु उत्तरमिति। भाद्रपदमासे भाद्रपदशुद्धचतुर्थ्यां गणेशचतुर्थी इति वयम् आचरणं कुर्मः। अस्तु, इदानीं 12 प्रश्नः अत्र आगतः अस्ति। भीष्माय इच्छामरणत्वम् इति वरं कः अयच्छत्? अत्र समयः आरब्धः। 4 विकल्पाः अपि सन्ति। अ कृष्णः, इ ब्रह्मा, उ शन्तनुः, ऋ वेदव्यासः। भीष्माय इच्छामरणत्वम् इति वरं कः दत्तवान्, कः अयच्छत्? शीघ्रं शीघ्रं चिन्तनं कृत्वा उत्तरं लिखन्तु। समयः अतीतः। इदानीं पश्यामः उत्तरम्। शन्तनुः साधु उत्तरमस्ति। भीष्माय इच्छामरणत्वम् इति वरं दत्तवान् तस्य पिता शन्तनुः एव। अस्तु, 13 प्रश्नः आगच्छति। सिद्धाः भवन्तु। अत्र आगतः प्रश्नः। राज्ञः हरिश्चन्द्रस्य पत्नी का? युष्माकं चिन्तनसमयः आरब्धः। 20 क्षणात्मकः कालः। अ भानुमतिः, इ चन्द्रमतिः, उ चन्द्रकला, ऋ कलावती। राज्ञः हरिश्चन्द्रस्य पत्न्याः नाम किम्? चिन्तनं कृत्वा लिखन्तु। समयः अतीतः। पश्यामः इदानीं किमस्ति साधूत्तरमिति। इ चन्द्रमतिः हरिश्चन्द्रस्य पत्न्याः नाम आसीत्। ये साधु उत्तरं लिखितवन्तः पूर्वमेव, अभिनन्दनानि तेभ्यः। 14 प्रश्नः अत्र। वाल्मीकेः आश्रमः कस्याः नद्याः तीरे आसीत्? प्रश्नः अत्र अस्ति। इदानीं समयः आरब्धः। 4 विकल्पाः अत्र सन्ति। अ तामसी, इ तपसा, उ तमसा, ऋ तापसी। वाल्मीकेः आश्रमः कस्याः नद्याः तीरे आसीत्? चिन्तनं कृत्वा उत्तरं लिखन्तु। समयः अतीतः। इदानीम् उत्तरं पश्यामः। तमसा इति। वाल्मीकेः आश्रमः तमसा नद्याः तीरे आसीत्। अस्तु, अग्रिमः प्रश्नः अत्र आगतः अस्ति। पृथा इति प्रसिद्धा का? चिन्तनार्थं समयः आरब्धः। अत्र 4 विकल्पाः अपि आगच्छन्। अ सीता, इ गङ्गा, उ द्रौपदी, ऋ कुन्ती। पृथा इति प्रसिद्धा का? एतासु कस्याः नाम पृथा इति आसीत्? समयः अभवत्। पश्यामः इदानीं किमस्ति उत्तरम्। ऋ कुन्ती। कुन्त्याः नाम पृथा इत्यपि आसीत्। अतः कुन्तीपुत्राः पार्थाः भवन्ति। पृथायाः अपत्यानि पुमांसः पार्थाः भवन्ति। विशेषतः अर्जुनस्य नाम पार्थः इति वयं शृण्मः। अस्तु, इदानीम् अग्रिमः प्रश्नः अत्र अस्ति। 16 प्रश्नः अस्ति। अरुणः सूर्यस्य डैश्। अस्तु, उत्तरं चिन्वन्तु। अत्र अ सारथिः, इ आचार्यः, उ पिता, ऋ पुत्रः। अरुणः सूर्यस्य डैश्। अत्र साधूत्तरं चित्वा पूर्णं कुर्वन्तु।
समयः अभवत्, पश्यामः किमस्ति। सारथिः अरुणः सूर्यस्य सारथिः अस्ति। अभिनन्दनानि लिखितवद्भ्यः। 17 प्रश्नः युष्माकं पुरतः। वज्रायुधार्थं कः ऋषिः स्वीय अस्थीनि दत्तवान्? वज्रायुधार्थं, वज्रायुध निर्माणार्थं कः ऋषिः स्वीय अस्थीनि दत्तवान्? प्रश्नः। चिन्तनार्थं समयः आरब्धः। 4 विकल्पाः अपि सन्ति। पश्यन्तु साधु उत्तरं किमस्ति इति। अ मरीचिः, इ दधीचिः, उ मतङ्गः, ऋ वसिष्ठः। वज्रायुधार्थं कः ऋषिः स्वीय अस्थीनि अयच्छत्? चिन्तनम् अभवत्। इदानीं समयः अपि अभवत्। पश्यामः साधु उत्तरम्। इ दधीचिः, दधीचिः स्वीय अस्थीनि एव वज्रायुध निर्माणार्थम् इन्द्राय दत्तवान्। अस्तु, 18 प्रश्नः अत्र आगतः अस्ति। धृतराष्ट्रम् उद्दिश्य राजनीतिं कः बोधितवान्? प्रश्नः एवमस्ति। 4 विकल्पाः आगताः। समयः आरब्धः। अ सञ्जयः, इ विदुरः, उ द्रोणाचार्यः, ऋ भीष्मः। धृतराष्ट्रम् उद्दिश्य राजनीतिं कः बोधितवान्? प्रश्नः। चिन्तनं कृत्वा उत्तरं लिखन्तु। समयः अतीतः अस्ति। पश्यामः किमस्ति उत्तरमत्र। इ विदुरः इति साधु उत्तरं। धृतराष्ट्रम् उद्दिश्य विदुरः राजनीतिं बोधितवान्। विदुरोपदेशः इति प्रसिद्धः भागः महाभारते अस्ति। अस्तु, अग्रिमः प्रश्नः 19 प्रश्नः अत्र अस्ति। अभिमन्योः पुत्रः कः? अभिमन्योः पुत्रस्य नाम किं? समयः आरब्धः। अत्र 4 विकल्पाः आगताः। अ तक्षकः, इ सुषेणः, उ परीक्षितः, ऋ घटोत्कचः। अभिमन्योः पुत्रस्य नाम किम् अस्ति? चिन्तयन्तु चिन्तयन्तु, उत्तरं लिखन्तु। अस्तु, समयः अभवत्। किं पश्यामः? साधु उत्तरम्। अस्तु, उ परीक्षितः इति अभिमन्योः पुत्रस्य नाम आसीत्। उत्तरं लिखितवन्तः इति भावयामि। अस्तु, अन्तिमः 20तमः प्रश्नः अत्र आगतः। जगति विद्यमानम् एकमात्रं हिन्दूराष्ट्रम् इति प्रख्यातः देशः कः? हिन्दूराष्ट्रमिति प्रख्यातः देशः अस्ति एषः। अस्तु, चिन्तनार्थं समयः आरब्धः। केवलं 20 क्षणात्मकः समयः। अ कन्दहारः, इ श्रीलङ्का, उ भारतं, ऋ नेपालः। हिन्दूराष्ट्रमिति प्रख्यातः देशः जगत्येव प्रख्यातः अस्ति हिन्दूराष्ट्रमिति। लेखनं समापयन्तु। पश्यामः इदानीम् उत्तरं किमस्ति इति। ऋ नेपालः, नेपालदेशः हिन्दूराष्ट्रमिति ते उद्घोषणमेव कृतवन्तः, भारतं नैव। अस्तु, अभिनन्दनानि। इदानीं युष्माकम् अङ्कान् परिशीलयन्तु। कति अङ्काः आगताः? 20 प्रश्नानां कृते कति साधु उत्तराणि भवन्तः चिन्तितवन्तः इति परिशीलयन्तु। सदापि स्मरन्तु, वदामि संस्कृतं नमामि भारतम् इति अस्माकं मन्त्रः अस्ति। धन्यवादः। पुनः मिलामः।